मैता मित्रधेयमेषु लोके स्वभिजयजमिति सेतं मित्राजानुराधेभ्यश्चरुन्निरमपत ततो वै समित्रधेयमेषु लोके स्वभ्युदेत मित्रधेयकुं हवा एषु लोके स्वभिजयति एतेन हविषागितते यौचैन देवं वेद सोऽत्रजुहोति मित्राजिस्वाहानुराधेभ्यः स्वाहा मित्रधेयाजिस्वाहाभिजित्यै स्वाहेति इन्द्रो वा कामयताम् रक्षतामुपहत्यै रोडा संवाधिश्रुतकुं रक्षाकस्य दिखागुं सन्न दिविनागो नामाग्नेरक्षोः सेवास्मात् रक्षाकस्य वाहन्नाम् देवस्वा सविता श्रपयद्वित्याः श्रुतप्रसूदेवेनग् श्रपयति वरशिष्ठेऽधुना कैत्याः रक्षतामुपहत्यै अग्निस्य तनुवम्मादिधागित्याः नदिदाहाय अग्नेहव्यगुं रक्षस्वेत्याः गुप्त्यै अविदहन्तः श्रपयति दिवातं विसृजते अग्निर्वाप पवित्रं रुजनमनृतं दुश्चरितं ऋजुकर्मकुं सत्यकुं सचरितम् अग्निरेवैनं रुजनादनृतात् दुश्चरितात् पाति ऋजुकर्मे सत्यसुचरिते पतति तस्मादिवमाशास्ते आत्मनो गोपीठाय शिरो वा एतद्यज्ञस्य दाखारः आत्मा ध्रुवा आखारमाखार्यध्रुवाकुं समनक्तिम् फादेदार्वाहारं प्रभाया आग्नेन्धं नागस्य पृष्ठायाभिषेक्तारं भ्रध्रस्य पृष्ठपाय पात्रनेगं देवलोकाय प्रेषितारं मनुष्यलोकाय प्रकृतारं देवलोकाय प्रेषितारं देवलोकाय प्रेषितारं मनुष्यलोकाय प्रकृतारं सर्वेभ्यो लोकेभ्यो उपधेक्तारं अवर्त्यै वधायोपमन्थितारं स्वर्गाय लोकाय भागदुःखं वरिष्ठाय नागाय परिवेष्टारम् अर्मेभ्यो हस्तिपम् इदन्द्यावापृथिवे भद्रमभूत् आर्ध्वसूक्तभाकम् उत नमो भाकम् हृद्यात्मसूक्तोच्यमग्ने सूक्तभागसि उपश्रुतो दिवः पृथिव्योः ओमन्मते तेऽस्मिन् यज्ञे यजमानद्यावा पृथिवीस्ताम् शृङ्गदे जीरदानु अत्र स्मु अप्रवेदे मृगव्यूति अभयङ्कृतौ वृष्टिद्यावा रीत्यापाम् आभरतुं शिक्षितं वज्रबाहु अस्माकम् इन्द्राग्नि अवतकुं शचीभिः इमेन ते अर्ष्मयः सूर्यस्य येभिः सभित्वं पितरो न आयन्न होदायक्षिदिन्द्राग्नि छागस्य हविषात्तामद्य मध्यतो मे दौद्धृतं पुराद्वेषोभ्यः पुरा पौरुषेय्या गृभः खस्तान्नूनं खासयाज्राणान्यवसप्रथमानाम् इडे भागंसस्वनः जिन्वगा जिन्मार्पतः तस्यास्ते भक्ष्यमानस्याम सर्वात्मानः सर्वगणाः ब्रध्रपिन्वस्वा तदतो मे माक्षायि कुर्वतो मे मोपदसत् दिशां कृप्तिरसि दिशो मे कल्पन्तां मे दिशः दैवीश्चमानुषीश्च तदाहुः द्वादशारत्नीरसना कर्तव्या त्रयोदशारत्नी यदि वृषभो वा एष ऋतूनां यः संवत्सरः तस्य त्रयोदशो मासो विष्टपं वृषभ एष यज्ञानां यदश्वमेधः यथा पार्श्वभस्य विष्टपम् एवमेतस्य विष्टपं त्रयोदशमरत्निं वृषणायामुपादधाति यथा ऋषभस्य विष्टपं दग्गस्करोति प्रदापति प्रदा सृष्ट्वा प्रेणानुप्राविशत ताभ्यः पुनः सम्भवितुं नाशक्नोत् सोऽब्रवीद रुद्रवदित्सः यो वेदः पुनः सम्भरति तन्देवाश्वमेधेनैव समभरन् ततो वैदार्ध्वमन् योऽश्वमेधेनेतदे प्रजापतिमेव सम्भरत्युर्ध्नोति पुरुषमालभते वैराजो वै पुरुषः भूर्भुवस्वः ओजोबलं ब्रह्मक्षत्रं यशो महत सत्यन्तपो नाम रूपममृतं चक्षुश्रोत्रं मन आयुः विश्वं यशो महत महः समन्तपोहरोभः जातवेदाय पापाभकोऽसि वैश्वानरो यद्वा वैद्युतोऽसि सम्प्रदाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं तदभ्यापवृत्स्वा भाश्चत्वारि च राज्ञी विराज्ञी आदित्योऽसि दिविश्रुतः चन्द्रमतः प्रतिष्ठा सयीदमन्तः विश्वं यक्षं विश्वं भूतं विश्वं सुभूतं विश्वस्य भर्ता विश्वस्य जनहिता तन्त्वोपदधेगामुदघमक्षितं प्रजापतिस्पासादयतु तया देवतयाङ्गिरसध्रुवासीदा चन्द्रमास्यादित्ये श्रुतः यच्छामृतं यच्छमर्त्यं यच्छ प्राणिदेच्छना सर्वास्ताष्टगाः कृत्वा उपगामजुगादधे तेन ऋषिना तेन ब्रह्मणा तया देवतयाङ्गिरसध्रुवासीदा सर्वास्त्रे सर्वान् पुंसः सर्वन्नस्त्रीपुंसयत सर्वास्ताः यावन्तः पापुंसवो भूमेः सङ्ख्याता देवमाजया